समिदाधानम् आचमनम् ॐ अच्युताय नमः ॐ अनन्ताय नमः ॐ गोविन्दाय नमः अङ्गवन्दनं केशव नारायण माधव गोविन्द विष्णो मधुसूदन त्रिविक्रम वामन श्रीधर हृषिकेश पद्मनाभ दामोदर पवित्रं धृत्वा दर्भेश्वासीनः दर्भान्धारयमाणः प्रार्थना परित्वाग्ने परिमृजामि आयुषा च धनेन च सुप्रजाः प्रजया भूयासं संसुवीरो वीरैः सुवर्चाः वर्चसा सुपोषः पोषैः सुगृहः ग्रुहा, गृहैः सुपतिः पत्या आ सुमेधा मेधया आ सुब्रह्मा आं ब्रह्मचारिभिः प्राणायामः ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ओगुं सत्यं ॐ तत्सवितुर्वरे भर्गो देवस्य धीमहि धियो <Dhiyo> यो नः प्रचोदयात् ओमापह ज्योतिरसः अमृतं ब्रह्म भूर्भुवःसुवरोम् सङ्कल्पः भगवद् आज्ञया भगवत्कैङ्कर्यरूपं श्रीमन्नारायणप्रीत्यर्थं प्रातः समिदानं करिष्ये परिसेचनं देवसवितप्रसुव होमः अग्नये ए समिधमाहा बृहते जातवेदसे यथा त्वमग्ने समिधा समिध्यसे ए एवं माम् आयुषा वर्चसा सन्या मेधया आ प्रजया आ पशुभिः ब्रह्मवर्चसेन अन्नाद्येन समेधयस्वाहा स्वाहा आ एधोऽसि एधिशी महिस्वाहा समिदसी समेधिशी महिस्वाहा तेजोसी तेजो मयि दे स्वाहा आपो अद्याचारिषुंपसेन समसृक्ष्मी पयस्वान्नग्न आगम तम म तम्मा संुम सृजवर्चसा स्वाहा वर्चसा सृजप्रजया धनेन च स्वाहा विद्युन्मे अस्य देवा इन्द्रो सहर्षिभिः स्वाहा अग्नये ये बृ॒हते नाकाय स्वाहा आ द्यावापृथिवीभ्यागु स्वाहा आ एष ते ए अग्ने समित्तया आवर्धस्व च आप्यायस्व च तयाहं वर्धमानाः भूयासम् आप्यायमानश्च स्वाहा यो मा आग्ने भागिनगुं सन्थमथा भागं चिकीर्षति अभागमग्ने तं कुरु मामग्ने भागिनं कुरु स्वाहा समिधमाधाय अग्ने सर्वव्रत भूयासग् स्वाहा आ परिशेचनं देवसवितप्रासावीः स्वाहा, परिशेचन। स्वाहा उपस्थानम् यत्ते क्ये येजस्तेहम यत ते ते तेजस्वी भूयास यने ते वर्चस्तेनाह वर्चस्वीयास ये अग्नेतेनाहं हरस हरस्वीयास मयि मेधा मयि प्रज मयि अग्निस्तेजो दधा मयि मेधा मयि प्रज मयींद्रंद्रि दधा मयि मेधां मयि प्रजां मयि सूर्यः भ्राजो दधातु अग्नये नमः मन्त्रहीनं क्रियाहीनं भक्तिहीनं हुताशन यद्धुतं तु मया देव परिपूर्णं तदस्तु ते प्रायश्चित्तान्यशेषाणि तपःकर्मात्मकानि वै यानि तेषाम् अशेषाणां श्रीकृष्णानुस्मरणं परम् कृष्ण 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 अभिवादनं स्वस्ति श्रद्धां नेधां यशः प्रज्ञां विद्यां बुद्धिं श्रियं बलम् आयुष्यं तेज आरोग्यं देहि मे मेहव्यवाहन श्रियं देहि मे मेहव्यवाहन ॐ नम इति समर्पणं कायेन वाचा मनसा इन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै श्रीमन्नारायणायेति समर्पयामि आचमनम् ॐ अच्युताय नमः ॐ अनन्ताय नमः ॐ गोविन्दाय नमः अङ्गवन्दनं केशव नारायण माधव गोविन्द विष्णो मधुसूदन त्रिविक्रम वामन श्रीधर ऋषिकेश पद्मनाभ दामोदर प्राणायामः ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ओगुं सत्यम् तत्सवितुर्वरे तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओमापह ज्योतिरसः अमृतं ब्रह्म भूर्भुवः सुवरोम् सङ्कल्पः भगवदाज्ञया भगवत्कैङ्कर्यरूपम् श्रीमन्नारायणप्रीत्यर्थं ब्रह्मयज्ञेन यख्ये ॐ भूः तत्सवितुर्वरे ॐ भुवः भर्गो देवस्य धीमहि ओगुंसुवः धियो यो नः प्रचोदयात् ॐ भूः तत्सवितुर्वरे भर्गो देवस्य धीमहि ॐ भुवः धियो यो नः प्रचोदयात् ओगुंसुवः तत्सवितुर्वरे एण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् हरिः ॐ अग्निमीळे पुरोहितं यज्ञस्य देवमृत्विजं होता आरं रत्नधाता मं हरिः ॐ हरिः ॐ इषे त्वोर्जेत्त्वा वायवस्थोपायवस्थो देवो वः सविता प्रार्पयतु श्रेष्ठतमाय कर्मणे हरिः ॐ हरिः ॐ अग्न आयाहि वीतये गृणानो हव्यदातये निहोता सत्सि बर्हिषि हरिः ॐ हरिः ॐ शन्नो देवीरभिष्टय आपो भवन्तु पीतये एोः अभिस्रवन्तु नः हरिः ॐ हरिः ॐ भूर्भुवस्सुवः तत्सपितुर्वरे एण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवःसुवः तत्सवितुर्वरे भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवःसुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवःसुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः तत्सवितुर्वरे एण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः तत्सवितुर्वरे एण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवःसुवः तत्सवितुर्वरे एण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् आत् ॐ भूर्भुवःसुवः सत्यं तपः तपःश्रद्धायां जुहोमि ॐ नमो ब्रह्मणे नमो अस्त्वग्नये नमः पृथिव्यै नम ओषधीभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि ॐ नमो ब्रह्मणे नमो अस्त्वग्नये नमः पृथिव्यै नम ओषधीभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि ॐ नमो ब्रह्मणे नमो नमोऽस्त्वग्नये नमः पृथिव्यै नम ओषधीभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि वृष्टिरसि पृश्च मे पाप्मानं वृता सत्यमुपागाम् वृष्टिरसि पृश्च मे पाप्मानं वृता सत्यमुपागाम् भगवदाज्ञया भगवत्कैङ्कर्यरूपम् श्रीमन्नारायणप्रीत्यर्थं देवऋषिपितृतर्पणं करिष्ये ब्रह्मादयः ये देवाः तान् देवान् तर्पयामि ब्रह्मादयः ये देवाः तान् देवान् तर्पयामि ब्रह्मादयः ये देवाः तान् देवान् तर्पयामि सर्वान् देवान् तर्पयामि सर्वान् देवान् तर्पयामि सर्वान् देवान् तर्पयामि सर्वदेवगणान् तर्पयामि सर्वदेवगणान् तर्पयामि सर्वदेवगणान् तर्पयामि सर्वदेवपत्नीस्तर्पयामि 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 सर्वदेवगणपत्नीस्तर्पयामि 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 कृष्णद्वैपायनादयः ये ऋषयः तान् ऋषिगुणंस्तर्पयामि कृष्णद्वैपायनादयः ये ऋषयः तान् ऋषिगुणंस्तर्पयामि सर्वान् ऋषिगुंस्तर्पयामि सर्वान् ऋषिगुंस्तर्पयामि सर्व ऋषिगणागुंस्तर्पयामि सर्व ऋषिगणागुंस्तर्पयामि सर्व ऋषिपत्नीस्तर्पयामि सर्वर्षिपत्नीस्तर्पयामि सर्व ऋषिगणपत्नीस्तर्पयामि सर्वर्षिगणपत्नीस्तर्पयामि प्रजापतिं काण्डर्षिं तर्पयामि प्रजापतिं काण्डर्षिं तर्पयामि सोमं काण्डर्षिं तर्पयामि सोमं काण्डर्षिं तर्पयामि अग्निं काण्डर्षिं तर्पयामि अग्निं काण्डर्षिं तर्पयामि विश्वान् देवान् काण्डर्षि विश्वान् देवान् काण्डर्षि गुंस्तर्पयामि देवताः उपनिषदः तर्पयामि सागंहिति देवताः उपनिषदः तर्पयामि याज्ञिकीर्देवताः उपनिषदः तर्पयामि याज्ञिकीर्देवताः उपनिषदः तर्पयामि वारुणीर्देवताः उपनिषदः तर्पयामि वारुणीर्देवताः उपनिषदः तर्पयामि हव्यवाहं तर्पयामि हव्यवाहं तर्पयामि विश्वान् देवान् काण्डरिशीगुंस्तर्पयामि विश्वान् देवान् काण्डर्षीगुंस्तर्पयामि ब्रह्माणघ स्वयं भुवं तर्पयामि ब्रह्माणघ स्वयं तर्पयामि विश्वान् देवान् काण्डऋषीं तर्पयामि विश्वान् देवान् काण्डऋषींस्तर्पयामि अरुणान् काण्डर्षीगुंस्तर्पयामि अरुणान् काण्डर्षीगुंस्तर्पयामि सदसस्पतिं तर्पयामि सदसस्पतिं तर्पयामि ऋग्वेदं तर्पयामि ऋग्वेदं तर्पयामि यजुर्वेदं तर्पयामि यजुर्वेदं तर्पयामि सामवेदं तर्पयामि सामवेदं तर्पयामि अथर्ववेदं तर्पयामि अथर्ववेदं तर्पयामि इतिहासपुराणं तर्पयामि इतिहासपुराणं तर्पयामि कल्पं तर्पयामि कल्पं तर्पयामि सोमः पितृमान् यमो अङ्गिरस्वान् अग्निः कव्यवाहनादयः ये पितरः तान् पितृगूंस्तर्पयामि सर्वान् पितृगूंस्तर्पयामि सर्वपितृगणान् तर्पयामि सर्वपितृपत्नीस्तर्पयामि सर्वपितृगणपत्नीस्तर्पयामि ऊर्जम् वहन्तीः अमृतम् घृतम् पयः कीलालम् परिश्रितम् स्वधास्थतर्पयत मे पितृन् तृप्यत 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 ॐ कृष्णार्पणमस्तु आचमनम् ॐ अच्युताय नमः ॐ अनन्ताय नमः ॐ गोविन्दाय नमः अङ्गवन्दनम् केशव नारायण माधव गोविंद विष्णु मधुसूदन त्रिविक्रम वामन श्रीधर ऋषिकेश पद्मनाभ दामोदर पवित्रं धृत्वा दर्भेश्वासीनः दर्भान्धारयमाणः प्रार्थना शुक्लाम्बरधरं विष्णुम् शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य द्विरदवक्त्राद्याः पारिशद्याः परः शतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये प्राणायामः ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ओगुं सत्यम् ॐ तत्सवितुर्वरे भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओमापह ज्योतिरसः अमृतं ब्रह्म भूर्भुवस्सुवरोम् सङ्कल्पः हरि ओं तत् श्रीगोविन्द गोविन्द गोविन्द शुभे शोभने मुहूर्ते अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमे पादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणे पार्श्वे शकाब्दे अस्मिन् वर्तमाने व्यवहारिके प्रभवादीनां षष्ठ्याः संवत्सराणां मध्ये शुभकृत् दक्षिणायने ग्रीष्मऋतौ कर्कटकमासे शुक्लपक्षे चतुर्दश्योपरि पौर्णमास्यायां शुभतिथौ वासरस्तु गुरुवासरयुक्तायां श्रवणनक्षत्रयुक्तायाम् आयुष्मान्नामयोग वणिज तदुपरि भद्रकरणयुक्तायां एवङ्गुण विशेषण विशिष्टायाम् अस्यां चतुर्दश्योपरि पौर्णमास्यायां शुभतिथौ तैष्याम् पौर्णमास्यायाम् श्रीमद्भगवद् आज्ञया भगवत्कैङ्कर्यरूपम् श्रीमन्नारायणप्रीत्यर्थम् अध्याय उत्सर्जन अकरण प्रायश्चित्तार्थम् अष्टोत्तरसहस्र अष्टोत्तरशतसङ्ख्यया कामोकार्षीत् मन्युरकार्षीत् इति महा महामन्त्रजपं करिष्ये कामोकार्षीत् नमो नमः कामोकार्षीत् नमो नमः कामोकार्षीत् मन्युरकार्षीन्नमो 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 नमः कामोकार्षीत् मन्युरकार्षीं न मो नमः कामोकार्षीत् मन्युरकार्षीन्नमो नमः कामोकार्षीत् मन्युरकार्षीन्नमो नमः कामोकार्षीत् मन्युरकार्षीन्नमो नमः कामोकार्षीत् मन्युरकार्षीन्नमो नमः कामोकार्षीत् मन्युरकार्षीं नमो नमः कामोकार्षीत् मन्युरकार्षीन्नमो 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 नमः नमः अच्युताय नमः ॐ अनन्ताय नमः ॐ गोविन्दाय नमः अङ्गवन्दनम् केशव नारायण माधव गोविन्द विष्णो मधुसूदन त्रिविक्रम वामन श्रीधर हृषिकेश पद्मनाभ दामोदर पवित्रं धृत्वा दर्भेश्वासीनः दर्भान् धारयमाणः प्रार्थना शुक्लाम्बरधरम् विष्णुम् शशिवर्णं चतुर्भुजम् प्रसन्नवदनम् ध्यायेत् सर्वविघ्नोपशान्तये यस्य द्विरदवक्त्राद्याः पारिषद्याः परशतम् विघ्नं निघ्नन्ति सततम् विश्वक्सेनम् तमाश्रये प्राणायामः ओम्भूः भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ओगुं सत्यम् ॐ तत्सवितुर्वरे भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओमापः ज्योतिरसः अमृतं ब्रह्म भूर्भुवः सुवरोम् सङ्कल्पः हरि ओं तत् श्रीगोविन्द गोविन्द गोविन्द गो शुभे शोभने मुहूर्ते अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमे पादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणे पार्श्वे शकाब्दे अस्मिन् वर्तमाने व्यवहारिके प्रभवादीनां षष्टिसंवत्सराणां मध्ये शुभकृत् नाम संवत्सरे दक्षिणायने ग्रीष्मऋतौ कर्कटकमासे शुक्लपक्षे चतुर्दश्योपरि पौर्णमास्यायां शुभतिथौ वासरस्तु गुरुवासरयुक्तायां श्रवणनक्षत्रयुक्तायां आयुष्मान्नामयोग वणिज तदुपरि भद्रकरणयुक्तायाम् एवङ्गुण विशेषण विशिष्टायाम् अस्यां चतुर्दश्योपरि पौर्णमास्यायां शुभतिथौ श्रीमद्भगवद् आज्ञया भगवत्कैङ्कर्यरूपम् श्रीमन्नारायणप्रीत्यर्थम् अध्यायोपाकर्म करिष्ये तदङ्गम् काण्डऋषितर्पणम् करिष्ये तदङ्गम् यज्ञोपवीतधारणम् करिष्ये तदङ्गम् कावेरीमहास्नानम् करिष्ये यज्ञोपवीतधारणविधिः यज्ञोपवीतधारणमहामन्त्रस्य ब्रह्मा ऋषिः दृष्टुप्छन्दः त्रयी विद्या देवता यज्ञोपवीतधारणे विनियोगः यज्ञोपवीतं परमं पवित्रं प्रजापते यत्सहजं पुरस्तात् आयुष्यम् अग्र्यं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः आचमनम् ॐ अच्युताय नमः ॐ अनन्ताय नमः ॐ गोविन्दाय नमः अङ्गवन्दनं केशव नारायण माधव गोविन्द विष्णो मधुसूदन त्रिविक्रम वामन श्रीधर हृषिकेश पद्मनाभ दामोदर उपवीतं भिन्नतन्तु जीर्णं कश्मलदूषितं विसृजामि जले ब्रह्मन् वर्चो दीर्घायुरस्तु मे प्रजापतिं काण्डर्षिं तर्पयामि प्रजापतिं काण्डर्षिं तर्पयामि प्रजापतिं काण्डऋषिं तर्पयामि सोमं काण्डर्षिं तर्पयामि सोमं काण्डर्षिं तर्पयामि सोमं काण्डरिषिं तर्पयामि अग्निं काण्डर्षिं तर्पयामि अग्निं काण्डर्षिं तर्पयामि अग्निं काण्डरिषिं तर्पयामि विश्वान् देवान् काण्डर्षीं तर्पयामि विश्वान् देवान् काण्डर्षीं तर्पयामि विश्वान् देवान् काण्डर्षीं तर्पयामि सागुंहितीः देवताः उपनिषदः तर्पयामि सागुंहितीः देवताः उपनिषदः तर्पयामि सागुंहितीः देवताः उपनिषदः तर्पयामि याज्ञिकीर्देवताः उपनिषदः तर्पयामि याज्ञिकीर्देवताः उपनिषदस्तर्पयामि याज्ञिकीर्देवताः उपनिषदः तर्पयामि वारुणीर्देवताः उपनिषदः तर्पयामि वारुणीर्देवताः उपनिषदः तर्पयामि वारुणीर्देवताः उपनिषदः तर्पयामि ब्रह्माणग तर्पयामि ब्रह्माणग तर्पयामि ब्रह्माणग तर्पयामि सदसस्पतिं तर्पयामि सदसस्पतिं तर्पयामि सदसस्पतिं तर्पयामि समर्पणं कायेन वाचा मनसा इन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै श्रीमन्नारायणायेति समर्पयामि इषेत्त्वा वायवस्थ उपायवस्थ देवोवःसविता प्रार्पयतु श्रेष्ठतमाय कर्मणे हरिः ॐ हरिः ॐ अग्निमी ईळे पुरोहितम् यज्ञस्य देवं ऋत्विजम् होता आरम् रत्नधातमम् हरिः ॐ हरिः ॐ अग्न आयाहि वीतये गृणानः हव्यदातये निहोता सत्सी बर्हिषि हरिः ॐ हरिः ॐ शन्नो देवी अभिष्टये आपो भवन्तु पीतये एोः अभिस्रवन्तु नः हरिः ॐ हरिः ॐ अथातः दर्शपूर्णमासौ व्याख्यास्यामः प्रातरग्निहोत्रं हुत्वा अन्यमावहनीयं प्रणीय अग्नि नत्वा दधाति नगतश्रियः अन्यमग्निं प्रणयति हरिः ॐ हरिः ॐ मयरसत जभनलग मयरसतजभनलगलघुसंमितं गौः घ्मा ज्मा क्ष्मा हरिः ॐ हरिः ॐ अयिवुण्लुक् एवं ऐ औच् हयवरट् लण््ञमगणनं जभञ्ज् घढधश् जभगढधश् कफ चटतौ कपय शशसर् हल् इति माहेश्वराणि सूत्राणि वृद्धिरादैच् अदेगुणः हरिः ॐ हरिः ॐ अथात छन्दसां विवृतिं व्याख्यास्यामः हरिः ॐ हरिः ॐ गीर्णः श्रेयः धेनवः श्रीः रुद्रस्तु नम्यः हि याज्या धन्येयं नारी पुत्रः हरिः ॐ हरिः ॐ अथातः सामयाचारिकान् धर्मान् व्याख्यास्यामः धर्मज्ञः समयः प्रमाणं वेदश्च चत्वारो वर्णाः ब्राह्मण क्षत्रिय वैश्य शूद्राः हरिः ॐ हरिः ॐ अथ कर्माणि आचारात् यानि गृह्यन्ते पूर्वपक्षाहः पुण्याहेषु कार्याणि यज्ञोपवीतिना प्रदक्षिणं हरिः ॐ ओम, हरिः ओम् अथ शिक्षां प्रवक्ष्यामि पाणिनीयं मतं यथा हरिः ओम् अथ नायः अथ नवादितः समानाक्षराणि द्वे द्वे स वर्ण ह्रस्वदीर्घे नप्लुतः पूर्वम् षोडशादितस्वराः शेषोऽव्यञ्जनानि हरिः ॐ हरिः ॐ अथातो धर्मजिज्ञासा हरिः ॐ हरिः ॐ अथातो ब्रह्मजिज्ञासा हरिः ॐ हरिः ॐ ॐ नमो ब्रह्मणे नमो अस्त्वग्नये नमः पृथिव्यै नम ओषधिभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि ॐ नमो ब्रह्मणे नमो अस्त्वग्नये नमः पृथिव्यै नम ओषधिभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि ॐ नमो ब्रह्मणे नमो नमोऽस्त्वग्नये नमः पृथिव्यै नम ओषधीभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि आरब्धा वेदाः आरब्धा वेदाः आरब्धा वेदाः ॐ शान्तिः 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 हरिः ॐ